जय राधे श्याम अथ रामरक्षास्तोत्रमन्त्रस्य अथ स्तोत्र चरितं रघुनाथस्य शत्कोटिप्रविस्तरम् एकैकमक्षरां एक पुं महापातकनाशनां ध्यात्वा नीलोत्पलश्यामं राम जानकी लक्ष्मणोपेतं जटामुकुटमण्डितां शाशीतूढधनुर्पाणपाणिं पाड़ नक्तिचरान्तकां सुलीलया जगत्रातुर्माविर्भूतमजं विभुं रामरक्षां पठेत् प्राज्ञः पापाग्निं सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजः कौशल्येयो त्रिषु पातु विश्वामेत्रप्रियः श्रुती घ्राणां मखत्राता मुखं सौमेत्रिवत्सलहा अथ श्रीरामरक्षास्तोत्रमन्त्रस्य जय श्री सीतारां राधे श्या धन्यवादः